श्रीमद वाल्मीकि रामायण युद्ध कांडम द्विष्टी तम सर्ग सतुराक्षसूलो निद्रा मद सकुलाजमागम श्रिया जुष्टम यपुल राक्षसानां सहस्रैष मृतः परमदुर्जयः गृहेभ्यः पुष्पवर्षेण कीर्यमानास् कीर्यमानस्तदाययो सहेमजालवितं भानुबास्वरदर्शनं ददर्श विपुलं रम्यं राक्षसेन्द्रनिवेशनम् सततदा सूर्य इजालं प्रविश्य रक्षोधिपते निवेशनं ददर्श दूरे ददर्श ददश दूरे ग्रज मासमनस्तं स्वयम्भुवं शक्र इवासनस्थम् भ्रातुः स वचनं भ्रातुः स भवनं गत्वा रक्षोगनसमन्वितः कुम्भकर्णः पदन्यासैर अकम्पयत मेदिनी सोऽगम्य गृहं भ्रातुः कक्ष्याम विहाय ददर्शो विघ्नमासीनं विमाने पुष्पके गुरुं अतद्रुष्ट्वा दशग्रीवः कुंभकर्णम् उपस्थितं तूर्णमुत्ताय संहृष्टः सन्निकर्षम् उपानयत् अतासीनस्य पर्यंके कुंभकर्णो महाबल भ्रातुर्ववंदे चरणौ किं कृत्यमिति चाब्रवीत् पुनः उदितोत्पत्य रावण परिशश्व परिशश्वजे सब्रात्रा सम्परिश्य वक्तो यतवच्छ यथावच्छाभिनन्दितः कुम्भकर्णशुभं दिव्यं, प्रतिपेदेवरासनं स तदासनमाश्रित्य कुम्भकर्णो माबलः संरक्तनयन क्रोधात् रावणं वाक्यमब्रवीत् किमर्थमहमाद्यादृत्य

रोषेण परीवृद्धाभ्याभ्याब्रवीद अयम ते सुमहाल सुमहान काल है शयन शयान से महाबल सुषुप्तस्व न जानीशे मम रामत भय येषदा शरति श्रीम सुग्रीव सहित समुद्रम लंगयि तो कुलं न परकृंदती हन्तपश्य स्वलङ्कायां वनानि पवनानि च सेतुना सुखमागत्य वानरै कार्णवं कृतं ये राक्षसा मुख्यमता मुख्यतमा हतास्ते वानरैर्युधि वानराणां क्षयं युद्धे न पश्यामि कथञ्चन न चापि वानरा युद्धे जितपूर्वाः कदा कदाचन तदेतङ्ग तदेतद्भयमुत्पन्नं रात्रस् त्रायस्वेह महाबल नाशय त्वमिन त्वमिव त्वमिमानद्य तदर्थं बोधितो भवान् सर्वक्षपित सर्वक्षपितकोशं च स त्वम् अभ्युपपद्यताम् अभ्यमां त्रायस्वे मां पुरीं लङ्कां बालवृद्धावशेषितम् सर्पशेषिता ब्रात्रुरते महाभाव कुरुकर्म सुदुष्क मय नोक्त पूर्व ही भ्रता कशि पर मम च स्ने पर च मे देवासुरेशु युद्धेशु बहुशो राक्षसर्षभ त्वया देव प्रतिव्युह निर्जिताश्चामरा युधि तदेतत् सर्वमातिष्ठ वीर्यं भीमपराक्रम नहिते सर्वभूतेषु दृश्यते सदृशो बलि कुरुष्व मे प्रियहितं द्रु उत्तमं यथा प्रियं प्रियरण प्रियरण बान्धव स्वतेजस व्यतय स्प, स्पत्न वाहिनी शरद पवन इवोद्यत महान इतिहाशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये युद्धकांडे द्विषष्टितमः